इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका लता आदौ मुख्यवार्ताः प्रधानमन्त्री नरेन्द्रमोदी कोरोना महामार्याः उपरान्तं ब्रिक्स देशानां मध्ये अधिकं सहयोगाय समाहूतवान् भारतेन अफगानिस्तानस्य प्रशासने समाजस्य सर्वेषां वर्गाणां सहभागितायाः आह्वानं कृतम् भारत ऑस्ट्रेलिया देशयोः मध्ये नवदिल्ल्याम् अद्य रक्षामन्त्रिस्तरीया वार्ता अभवत् देशे साम्प्रतं यावत् सप्तत्रिंशत् लक्षाधिक द्विसप्तति कोटि जनेभ्यः सूच्यौषधं प्रदत्तम् अद्य सम्पूर्णेऽपि देशे श्रद्धया हर्षोल्लासेन च गणेश चतुर्थी पर्व आयोज्यते राष्ट्रपतिना उपराष्ट्रपतिना प्रधानमन्त्रिणा च देशवासिभ्यः शुभकामनाः प्रदत्ताः अपि च भारत इंग्लैण्डयोः मध्ये आयोक्ष्यमाणा पञ्चमी अन्तिमा च स्पर्धा कोरोना भयकारणेन निरस्ता प्रियाः श्रोतारः देशे कोविड महामारी संकटं इदानीमपि पूर्णतो न दूरीभूतम् भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु असावधानतां नैव आचरन्तु सहैव सुरक्षायाः उपायत्रयस्य संकल्पमपि स्वीकुर्वन्तु मुखनासिकावरकं धारयन्तु सामाजिक दूरतां पालयन्तु पाणिपादं च यथासमयं प्रक्षालयन्तु औषधमपि सावधानता अपि वार्ताः विस्तरेण प्रधानमन्त्री नरेन्द्रमोदी त्रयोदशं ब्रिक्स शिखर सम्मेलनं सम्बोधितवान् दृश्य श्रव्य प्रणाल्या आयोजितस्य अस्य शिखर सम्मेलनस्य मुख्यः विषयः आसीत् निरन्तरतायै समेकनाय साहमत्यर्थं च अन्तर ब्रिक्स सहयोगः प्रधानमन्त्री उक्तवान् यत् महामार्याः उपरान्तं विश्वस्य पुनः परिष्काराय ब्रिक्सदेशाः महत्वपूर्णां भूमिकां निभालयितुं शक्नुवन्ति तेन जगतः सशक्तीकरणाय ब्रिक्सदेशानां भूयोऽपि सहयोगः समाहूतः प्रोक्तं यत् कार्ययोजनासु उदारता नवोन्मेषशीलता विश्वसनीयता निरन्तरता अथ स्थायित्वस्य सिद्धान्तानाम् अनुसारं ब्रिक्सदेशानां मध्ये सहयोगः भवेत् अपरत्र श्रीमोदी रचनात्मकरूपेण आंकिक उपकरणानां प्रयोगपुरस्सरं नवाचारस्य विस्तारे बलं प्रदत्तवान् महामारिकाले भारतस्य सहयोगार्थं प्रधानमन्त्रिणा ब्रिक्स सदस्येभ्यः धन्यवादः प्रदत्तः अत्रान्तरे ब्रिक्स देशानां नेतारः उक्तवन्तः यत् अफगानिस्तानस्य भूमेः प्रयोगः न कथमपि आतंकवादिगतिविधीनां कृते भविष्यति तत्र आतंकिनां पोषणाय कथमपि नैव अनुमतिः दास्यते अफगानिस्ताने शान्तिस्थिरतायाः प्रवर्तनार्थमपि ब्रिक्स देशाः समाहूताः अवधेयं यत् अस्मिन् ब्रिक्स सम्मेलने रूस चीन दक्षिणाफ्रीका ब्राजील देशानां अध्यक्षाः सहभागितां कृतवन्तः ऑस्ट्रेलियायाः विदेशमन्त्री मैरिश पायने रक्षामन्त्री पीटर दत्तन इत्यसौ च अद्य नवदिल्लीं सम्प्राप्तौ रक्षामन्त्रिणा राजनाथसिंहेन ऑस्ट्रेलियायाः रक्षामन्त्रिणा पीटर दत्तन इत्यमुना समं वार्तां कृतवान् अनन्तरं रक्षामन्त्री वार्ताहर सम्मेलनं सम्बोधितवान् इतः परं ऑस्ट्रेलियायाः विदेशमन्त्री मैरिश पायने भारतपक्षतः डॉ विदेशमन्त्री एस जयशंकरः च द्वयोः देशयोः विदेशमन्त्रालययोः वरिष्ठाधिकारिभिः सह उपवेशने सहभागं करिष्यतः अस्मिन् उपवेशने क्षेत्रीय अन्ताराष्ट्रियेषु विषयेषु चर्चा भविष्यति राष्ट्रव्यापि सूच्यौषधाभियाने इदानीं यावत् सप्तत्रिंशत् लक्षोत्तर द्विसप्तति कोट्यधिकाः जनाः सूच्यौषधं प्राप्तवन्तः विगते अहोरात्रे सप्तषष्टि लक्षाधिक अष्टपञ्चाशत् सहस्रं जनेभ्यः सूच्यौषधं प्रदत्तम् पञ्चत्रिंशत् सहस्राधिकाः नूतनाः संक्रमिताः समागताः सप्तत्रिंशत् सहस्रं च स्वस्थाः अभवन् केन्द्रीय स्वास्थ्य मन्त्रालयेन उक्तं यत् भारते स्वास्थ्य लाभमितः मितिः 97.49 मिता वर्तते
जनजातीय प्रकरणानां मन्त्रालयेन अखिल भारतीयायुर्वेदानुसन्धान संस्थानेन च अद्य नवदिल्ल्यां प्रशासनेतर समवायेभ्यः एका कार्यशाला आयोजिता। अस्यां कार्यशालायां पोषक माह सम्बद्धानां गतिविधीनां प्रशिक्षणं प्रदत्तम्। कार्यशालायां 70+ संस्थानानि प्रतिभागं कृतवन्ति। इमानि संस्थानानि स्वास्थ्यक्षेत्रे कार्यं कुर्वन्ति। कार्यशालायां गर्भावस्थायां समुचिताहारः, मातृत्व सुरक्षादि विषयाः प्रशिक्षिताः। श्रोतारः संस्कृतवार्तायाः संस्करणम् इदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। सरदार इकबाल सिंह लालपुरा अद्य नवदिल्ल्यां राष्ट्रिय अल्पसंख्यक आयोगस्य अध्यक्षपदं स्वीकृतवान्। अत्रावसरे अल्पसंख्यक कार्यमन्त्री मुख्तार अब्बास नकवी अपि उपस्थितः आसीत्। मुख्तार अब्बास नकवी अवोचत् यत् सरदार इकबाल सिंह लालपुरा निज अनुभवस्य आधारेण आयोगस्य संचालनं करिष्यति। प्रधानमन्त्रिणः नरेन्द्रमोदिनः जनानां हिताय कृतं संकल्पं च पूरयिष्यति। एतदतिरिच्य दीर्घकालात् लम्बितस्य गतशताब्दस्य सिक्खोपद्रवस्य यथाशीघ्रं समाधानं करिष्यति। भाजपेति दलेन पश्चिमबंगालस्य त्रयाणां विधानसभासनानां उपनिर्वाचनाय प्रत्याशिनां उद्घोषणा कृता। भाजपादलेन पश्चिमबंगालस्य मुख्यमन्त्रिपदारूढां ममता बैनर्जी इत्येनां विरुध्य भवानीपुर विधानसभासनात् प्रियंका टिबरीवाल प्रत्याशित्वेन उद्घोषिता। समसीरगंज विधानसभाया प्रत्याशी मिलघोष, जांगीपुर विधानसभाया प्रत्याशी च सुजीतदास वर्तेते। अवधेयं यत् उपनिर्वाचनाय मतदानं सितम्बर मासस्य 30 दिने भविष्यति। मतगणना च अक्टूबर मासे 3 दिने निर्धारिता अस्ति। राष्ट्रपतिः रामनाथ कोविन्दः तमिलनाडु उत्तराखण्ड राज्ययोः राज्यपालौ नियुक्तवान्। नगालैण्डस्य राज्यपालः आर एन रविः तमिलनाडोः राज्यपालत्वेन नियुक्तः। सेवानिवृत्तः सैन्याधिकारी लेफ्टिनेंट जनरल गुरमीत सिंहः उत्तराखण्डस्य राज्यपालः नियुक्तः। पंजाब राज्यपालस्य अतिरिक्तं प्रभारं संभालयन् तमिलनाडोः राज्यपालः बनवारीलाल पुरोहितः साम्प्रतं पंजाबस्य नियमित राज्यपालत्वेन नियुक्तः। राष्ट्रपतेः सचिवालयस्य अनुसारं असमस्य राज्यपालाय प्रोफेसर जगदीश मुखी वर्याय नियमित व्यवस्था पर्यन्तं नगालैण्डस्य राज्यपाल कार्यभारं प्रदत्तम् अस्ति। भारत इंग्लैण्डयोः मध्ये क्रीड्यमानायाः क्रिकेट निकष श्रृंखलायाः पञ्चमा अन्तिमा च स्पर्धा कोविड संक्रमण प्रभावात् निरस्तीकृता। स्पर्धायाः होरात्रयपूर्वमेव अयं निर्णयः स्वीकृतः। इंग्लैण्ड देशस्य क्रिकेट क्रीडाभिकरणेन आधिकारिके वक्तव्ये क्रीडायाः निरस्तीकरणस्य निर्णयः प्रसारितः। इतः प्राक् दलद्वयस्य क्रिकेटाभिकरणयोः मध्ये विहिते उपवेशने साहमत्येन एषः निर्णयः कृतः। अवधेयमस्ति यत् भारतीयं दलं श्रृंखलायां 2-1 स्पर्धान्तरालेन अग्रेसरं वर्तते। गणेशचतुर्थी पर्व अद्य सम्पूर्णदेशे महदोल्लासेन प्रारब्धः। इदं पर्व भगवतः श्रीगणेशस्य जन्मोत्सवरूपेण परिपाल्यते। अस्मिन् पर्वणि जनाः गृहेषु गणपतेः प्रतिमां संस्थाप्य पूजार्चनां कुर्वन्ति। दशदिवसेषु परिपाल्यमाने अस्मिन् महोत्सवे नैके धार्मिकोत्सवाः आयोज्यन्ते। दशमे दिने मूर्तिविसर्जनेन सह पर्वणः पूर्तिः भवति। अत्रावसरे राष्ट्रपतिः रामनाथकोविन्दः, उपराष्ट्रपतिः वेंकैयानायडुः, प्रधानमन्त्री नरेन्द्रमोदी च देशवासिभ्यः शुभकामनाः प्रदत्तवन्तः। इति वार्ताः।